श्री सद्गुरुवाच योषित् पुरुष संयोगे यावदिच्छा प्रजायते गोपी भावं न जानन्ति तावत् कामपराजनाः जन्मान्तर सहस्रेषु प्रकुर्वन् भक्ति साधनम् अन्ते प्राप्नोति गोविन्दे प्रेम भक्तिं महीतुकीं बहवो दुर्लभाश्चैव कृष्ण प्रेम परायणाः प्रकाशते क्वापि पात्रे प्रेम भक्तिः अहेतुकी तमोभूतमिदं सर्वम् अव्यक्तं पुरुषोत्तमः तत्र सुप्तं च पुरुषं निरीक्ष्य भगवान् हरिः स्वादिन्या परया शक्त्या स्वभावेन च चोदितः सृष्ट्वा जगदिदं सर्वं प्रविश्य स्वयमेव हि प्रदातु कामो जीवेभ्यः पुरुषार्थचतुष्टयम् विराटे पुरुषरूपेण तस्थौ स्थूलमुर्धरः तत्रापि मायया मुग्धं जीववर्गं विलोक्य सः वेदं प्रकाशयामास पुरस्कृत्य प्रजापतिम् असुरैः पीडितं चापि वेदमार्गं पुनः पुनः नानावतारभेदेन परिपालयति प्रभुः एवं निसक्तभं दुर्हि परमात्मा सनातनः तम् अवज्ञाय मूढात्मा निमज्जति भवार्णवे स्वभावतः सम्प्रवृत्तं कारुण्यं तदहेतुकम् विज्ञाय धीराः कवयः तमेव शरणङ्गताः अशक्तानां योगमार्गे गन्तुं जीवात्मनां नमो कृष्णस्य करुणासिन्धोः पदमेवावलम्बनं सनातनं देवदेवं योगिनामपि दुर्लभं वशीकुर्वन्ति भक्तिव रसिका वैष्णवोत्तमाः भागवता ऊचुः पदसृष्टिरहस्यं तदस्माकं गुरुपुङ्गवा यस्य स्मरणमात्रेण कृष्णभक्तिः प्रजायते श्री सद्गुरुवाच निर्गुणं च निराकारमव्यक्तं परमव्ययं कृष्णाख्यं शाश्वतं नित्यं पूर्णं ब्रह्म सनातनम् अनन्तशक्तिसंयुक्तं सर्वकारणकारणं ह्लादिन्या परया शक्त्या परिष्वक्तमभूत्तदा परमात्मा निराकारो दिव्यरूपमुपेत्य सः रमणीयरसाकारो ज्योतिरभ्यन्तरस्थितः दिव्यपीताम्बरधरः सर्वाभरणभूषितः मन्दस्मितमुखाब्जश्च द्विभुजो मुरलीधरः व्यत्यस्तचरणाम्बोजनिबद्धमणिगोपुरः नित्ययौवनमूर्तिश्च नीलज्योतिर्मयो हरिः स्वयंभूः शाश्वतो नित्यः परमे व्योम्य संस्थितः अपश्यदात्मनात्मानमाद्यमेकं सनातनम् एकाकीनं तु कामश्च ददेच्छन्नितरं विभुः सस्मारह्लादिनीं शक्तिमात्मनो रसरूपिणीम् आविरासितदा देवी पराशक्तिः परमात्मनः स्वरूपेणैव दिव्येन ज्योतिरभ्यन्तरे स्तनः कोटिविद्युत्समाना सा किशोरी नवयौवना दिव्यसौन्दर्यनिलया नानाभावसमाकुला दिव्यक्षौभपरिधाना सर्वाभरणभूषिता धनान्दोलितदीर्घाक्षी प्रेमपूरितभाषणा स्ववामाङ्केन षण्णां तां परिरभ्यततो विभुः अद्भुतप्रेमभरितमाध्यं वितुरमा प्रभुः कृष्णस्य स्पर्शमात्रेण सा भवत्प्लकाङ्किता सद्यो विनिसृतास्तस्याः किरणाश्च सहस्रशः ते सर्वे राधिका देव्या महाशक्तस्य अंशरश्मयः अङ्गीकृत्य स्वरूपाणि परितः तस्तुरच्युतं ललिताय सखीवृन्दवेदद्वीक्ष्य च राधया रासक्रीडां समारेभे परमव्योम्निमाधवः एवं रासरसोन्मत्तं राधिका रसरूपिणी दिव्यं लीलास्थलं प्राप्तुं चोदयामास केवशं सद्यः सङ्कल्पमात्रेण सत्यसङ्कल्प ईश्वरः प्रादर्शयत् परेभ्योऽग्नि गोलोकं शाश्वतं परं वृन्दावनं गोवर्धनं यमुनां च महानदीं पुलिनानि विचित्राणि गोकुलं च लतागृहं प्रकाश्य प्रकृपया देवो नित्यं लीला नित्यलीलां चकार सः परमप्रेमसम्मुग्धा राधा तं परिषस्तुते तत्परिष्वङ्गमात्रेण बभूव पुलकाङ्कितः तस्यापि रोमकूपेभ्यो गोपाः सर्वे विनिर्युः सर्वे नित्यस्वरूपाश्च सर्वे श्रीकृष्णपार्षदाः लीलारसाय सम्भूताः ब्रह्मणः परमात्मनः एवं गोलोकभुवने शाश्वते नित्यनिर्मले मूले कल्पकवृक्षस्य चिन्तामणिमये गृहे रत्नसिंहासने दिव्ये समासीनश्च राधया सखीजनसमेतश्च राजते रसिकेश्वरः आद्यं विदुरम् आश्रित्य जगत्सर्वं प्रवर्तते तस्मादेवात्र निखिलं योषित्पुरुषविग्रहं श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जय प्रेमिकेन्द्र सद्गुरुदेव भगवान की जय। कृष्ण कन्हैया लाल की जय।